इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया स्वच्छ सर्वेक्षण पुरस्काराः प्रदत्ताः। इन्दौर सूरत नगरे च देशस्य सर्वाते स्वच्छ नगरत्वेन चयनिते। जम्मूकश्मीरस्य क्रिकेट भ्रष्टता प्रकरणे प्रवर्तन निर्देशालयेन नेशनल कॉन्फ्रेंस इति दलाध्यक्षाय फारूक अब्दुल्ला इत्यस्यै अन्वीक्षणार्थं सामुख्यादेशो दत्तः। इंडिगो इति वायुद्योगेन अहमदाबादतः अयोध्यापर्यन्ताय प्राणप्रतिष्ठाम् अभिलक्ष्य राममन्दिरस्योद्घाटन समारोहाय वायुयानसेवा समारब्धा। भुजुण्डेलक्ष्यभेदन क्रीडायां रिदम सांगवानेन इंडोनेशिया देशस्य जाकार्ता नगरे एशियाई क्वालिफायर इत्यस्मिन् 25 मीटर मितं भुजुण्डेलक्ष्यभेदन स्पर्धायां कांस्यपदकं विजित्य देशस्य कृते 16तमं स्थानं प्राप्तम्। अपि च पुरुषाणां 57 किलोग्राम भारवर्गीय द्वन्द्वयुद्धे भारतस्य अमन शेहरावतेन क्रोएशियायाः राजधान्यां जेग्रीव ओपन इत्यस्यां स्पर्धायां स्वर्णपदकं समर्जितम्। अथ वार्ताः विस्तरेण। राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया स्वच्छ सर्वेक्षण पुरस्काराः प्रदत्ताः। इन्दौर सूरत नगरे च देशस्य सर्वाते स्वच्छ नगरत्वेन चयनिते। एते द्वे नगरे अद्य 1,00,000 जनसंख्यायुतेषु नगरश्रेणीषु जाते स्वच्छता सर्वेक्षण गतवर्षस्य स्वच्छ नगर पुरस्कारेण सम्मानिते। इन्दौर नगरेण सातत्येन 7मः पुरस्कारोऽयं प्राप्तः। अस्यामेव श्रेण्यां नवी मुम्बई इत्यनेन नगरेण 3यं स्थानं प्राप्तम्। राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया नवदिल्ल्यां भारतमण्डपम् इत्यत्र केन्द्रीय आवासन अथ नागर कार्य मन्त्री हरदीप सिंह पुरी इत्यनेन सह अन्येषाम् अधिकारिणाम् उपस्थितौ स्वच्छ सर्वेक्षण 23,200 इति पुरस्काराः प्रदत्ता। 1,00,000तः न्यून जनसंख्यायुतानां नगराणां श्रेण्यां महाराष्ट्रे सास्वाद, छत्तीसगढ़े पाटन अथ महाराष्ट्रे एव लोनावाला इत्येतैः नगरैः स्वच्छ नगरेषु 3 शीर्षस्थानानि प्राप्तानि। एतन्मध्ये महाराष्ट्राय राज्याणां श्रेण्यां स्वच्छतार्थं प्रथमः पुरस्कारः, मध्यप्रदेशाय द्वितीयः पुरस्कारः, छत्तीसगढ़ाय च तृतीयः पुरस्कारः अपि प्रदत्तः। उत्तर प्रदेशतः वाराणसी प्रयागराजाभ्यां स्वच्छ गंगा नगरेषु 2 शीर्षस्थाने लब्धे। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया स्वकीये संबोधने उक्तं यत् केन्द्र सर्वकारेण अन्यैः संघटनैश्च राष्ट्रे स्वच्छ भारत अभियानं महत्वपूर्ण आन्दोलन निर्माणे महत्वपूर्णा भूमिका निर्वोढा। तया उक्तं यत् स्वच्छ भारत अभियानम् अनेन अभियानेन युतेभ्यः लक्षाधिकेभ्यः जनेभ्यः आजीविकाणः प्रदत्ताः। राष्ट्रपतिना स्वच्छ भारत अभियाने योगदानाय स्वच्छता मित्रेभ्यः धन्यवादान् व्याहरन्त्या उक्तं यत् अभियानेऽस्मिन् तेषां योगदानं सम्मुल्लेखनीयम् अस्तीति। तया देशस्य युववर्गैः भारतं विश्वस्मिन् स्वच्छ राष्ट्र विनिर्माण दिशि योगदानाय अभ्यर्थना कृता। अवसरेऽस्मिन् आवासन अथ नागर कार्यमन्त्री हरदीप सिंह पुरी इत्यनेनापि तथ्यपरकीय समुद्बोधनं दत्तम्। आकाशवाण्याः वार्ताहरेण सह विशेष चर्चायां मध्यप्रदेशस्य मुख्यमन्त्रिणा मोहन यादवेन सातत्येन इन्दौर नगराय 7तम स्वच्छ नगर पुरस्कारवाप्तये प्रसन्नता व्यक्तीकृता। छत्तीसगढ़स्य मुख्यमन्त्री वेणुदेव सायेनापि छत्तीसगढ़ाय 3य पुरस्कारवाप्तये प्रसन्नता व्यक्तीकृता। जम्मूकश्मीरस्य क्रिकेट भ्रष्टता प्रकरणे प्रवर्तन निदेशालयेन नेशनल कॉन्फ्रेंस इति दलाध्यक्षाय फारूक अब्दुल्लाह इत्यस्यै अन्वीक्षणाय सामुख्योदेशः दत्तः। ध्यातव्यम् अस्ति यत् प्रकरणेऽस्मिन् अर्थ अनियमिततायै श्री अब्दुल्लाह 22,200 प्रवर्तन निदेशालयेन प्राथमिक्यां समुट्टङ्कितः आसीत्। इंडिगो इति वायुद्योगेन अहमदाबादतः अयोध्यापर्यन्ताय प्राणप्रतिष्ठाम् अभिलक्ष्य राममन्दिरस्योद्घाटन समारोहाय वायुयान सेवा समारब्धा। भगवतः श्रीरामपादानां विग्रह प्रतिष्ठापनं तस्मिन् प्राणप्रतिष्ठा च अस्य मासस्य 22 दिनाङ्के समाचरिष्यते।
तीर्थस्थलमिमं यावत् समागमनाय यात्रिभ्यः नैकविधानि यानानि व्यवस्थाः क्रियमाणाः सन्ति। राज्यस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन अद्य इंडिगो इत्यस्य वायुयानस्य प्रचलनात्मकम् उद्घाटनं विहितम्। प्रसंगेऽस्मिन् मुख्यमन्त्रिणा प्रोक्तं यत् नैकेभ्यः अन्येभ्यः नागरिकेभ्यः अपि अयोध्यायाः महर्षि वाल्मीकि वायुस्थानं प्रति वायुयानानां शीघ्रमेव प्रचालनं समारप्स्यते, येन अत्रत्याः युवानः वृत्त्या लाभान्विताः च भविष्यन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। संसदि आयव्यय विवरणात्मक सत्रस्यारम्भः अस्य जनवरी मासस्य 31 दिनाङ्के भविष्यति। आगामी फरवरी मासस्य 9 दिनाङ्कं यावत् सत्रं नैरन्तर्येण चलिष्यति। वित्तमन्त्री निर्मला सीतारमणः फरवरी मासस्य 1 दिनाङ्के अन्तरिम आयव्यय विवरणं प्रस्तौष्यति। सत्रस्यारम्भः सदनयोः संयुक्तोपवेशने राष्ट्रपतेः सम्बोधनानन्तरं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः महाराष्ट्रे 30 कोटितोप्यधिकानां विभिन्न विकास परियोजनानां उद्घाटनं शिलान्यासं च करिष्यति। श्रीमोदी नगरीय परिवहन आधारभूत संरचनां सुदृढीकरणपुरस्सरं यातायात गतिशीलतायां सरलतया च परिष्काराय अटल बिहारी वाजपेयी सेवारे नावा सेवा अटल सेतु इत्यस्य उद्घाटनम् अपि विधास्यति। अटल सेतोः निर्माणं प्रायः 40,817 कोटितोप्यधिक व्ययेन अभवत्। अटल सेतु 21.8 किलोमीटर मितं यावत् सुदीर्घं वर्तते। सेतोः 16.5 किलोमीटर मितं यावत् भागं समुद्रे 5.5 किलोमीटर यावत् भागं भूमौ विद्यते। अनया आधारभूत विकास परियोजनया ऑरेंज गेट मरीन ड्राइव इत्येतयोः मध्ये यात्रा शीघ्रं सरलं च भविष्यति। प्रधानमन्त्री सूर्या क्षेत्रीय भूरिशः पेयजल परियोजनायाः प्रथमचरणं राष्ट्राय समर्पयिष्यति। 75,900 कोटितोप्यधिकरूप्यकाणां व्ययेन निर्मिताय अनया विकास परियोजनया महाराष्ट्रस्य पालघर ठाणे मण्डलयोः पेयजलापूर्ति भविष्यति, येन प्रायः 14 लक्षं यावत् जनाः लाभान्विताः भविष्यन्ति। कार्यक्रमावधौ श्रीमोदी प्रायः 200 कोटिरूप्यकाणां रेलमार्ग परियोजनाः राष्ट्राय समर्पयिष्यति। एतेषु औद्घाटनिक कार्यक्रमेषु उरण खारकोपर रेलमार्गस्य द्वितीयचरणस्य लोकार्पणं सम्मिलितम् अस्ति, येन नवी मुम्बईतः सम्पर्कं संवर्धिष्यते। पूर्वं प्रचल्यमानं नेरूल बेलापुरात् खारकोपरयोः मध्ये उपनगरीय सेवाः सम्प्रति उरण यावत् संवर्धिष्यते। प्रधानमन्त्री उरण रेल स्थात्रात् खारकोपर यावत् EMU इत्यस्य उद्घाटनं हरितध्वजं प्रदर्शनपूर्वकं करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः महाराष्ट्रस्य नाशिके 27तमस्य राष्ट्रीय युव महोत्सवस्य उद्घाटनं करिष्यति। सः देशस्य यूनामपि सम्बोधयिष्यति। स्वामी विवेकानन्दस्य आदर्शाणां तस्य विचाराणां च सम्माने एव राष्ट्रीय युव दिवसस्यायोजनं भवति। भुसुण्डी लक्ष्यभेदन क्रीडायां रिदम सांगवानेन इंडोनेशिया देशस्य जकार्ता नगरे एशियाई क्वालिफायर इत्यस्मिन् 25 मीटर मितं भुसुण्डी लक्ष्यभेदन स्पर्धायां कांस्य पदकं विजित्य देशस्य कृते 16तमं स्थानं प्राप्तम्। तेन पेरिस ओलंपिक इत्यस्मिन्नपि प्रवेशो वाप्तः। पुरुषाणां 57 किलोग्राम भारवर्गीय द्वन्द्वयुद्धे भारतस्य अमन शेहरावतेन क्रोएशियायाः राजधान्यां जेग्रीव ओपन इत्यस्यां स्पर्धायां स्वर्णपदकं समर्जितम्। तेन अन्तिमद्वन्द्वेऽस्मिन् चीनदेशस्य जो वान हाउ इत्यमुं ह्यः पराजित्य भारताय प्रथमं पदकं प्रदत्तम्। इति वार्ताः।